नाथ निज भक्त जनोत्तराणाम् सालोक्य दान परदेव गणैक बन्धु आलोकनीय सुषमावृत चारुमूर्ते श्रीवातमन्दिरपते तव सुप्रभातम्। प्रद्योतनस्य किरणैररुणैर्निकामम् विद्योतमानमखिलम् वितदाब्दजालम् सद्यो विभाति दिवि शोणवितानतुल्यम् श्रीवातमन्दिरपते तव सुप्रभातम्। गोविन्द कृष्ण मधुसूदन वासुदेवेत्याविर्मुद परमभक्त जना च पन्तः हे विश्वरूप तव विग्रहमानमन्दि श्रीवातमन्दिरपते तव सुप्रभातम्।